सर्वभूतेषु निद्रारूपेण संस्थितां नमस्तस्यै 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 नमो नमः स्वाहा सर्वभूतेषु क्षिरारूपेण संस्थितां नमस्तस्यै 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 नमो नमः स्वाहा देवी सर्वभूतेषु छायारूपेण संस्थितां नमस्तस्यै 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 नमो नमः स्वाहा देवी सर्वभूतेषु शक्तिरूपेण संस्थितां नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु कृष्णारूपेण संस्थितां नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु लक्षारूपेण संस्थितां नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः स्वाहा देव्याय नमः तदङ्गत्तेन लक्ष्मीनारायणः वनम् ओम सहस्रजीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भौमिं विश्वतो वृद्धा आचार्यश्च नमः स्वाहा नारायणाय नमः।